ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। श्रीभगवानुवाच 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 कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन अर्जुन उवाच अर्जुन उवाच अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन कथं भीष्महं संख्ये द्रोणं च मधुसूदन कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन इषुभिः प्रतियोत्स्यामि पूजार्ह वरिसूदन इषुभिः प्रतियोत्स्यामि पूजार्ह वरिसूदन कार्पण्यदोषोपहत स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः कार्पण्यदोषोपहत स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः कार्पण्यदोषोपहत स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयः स्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् यश्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् यश्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् श्रीभगवानुवाच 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 अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश भाषसे अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश भाषसे गतासून गतासूंश्च नानुशोचन्ति पण्डिताः गतासून गतासूंश्च नानुशोचन्ति पण्डिताः गतासून गतासूंश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् न चैव न भविष्यामः सर्वे वयमतः परम् न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुखदुःखदाः मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुखदुःखदाः मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुखदुःखदाः आगमापायिनो अनित्यास्तां स्थितिक्षस्व भारत आगमापायिनो नित्यास्तां स्थितिक्षस्व भारत आगमापायिनो नित्यास्तां स्थितिक्षस्व भारत यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः नासतो विद्यते भावो नाभावो विद्यते सतः नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्त्वनयोस्तत्त्वदर्शिभिः उभयोरपि दृष्टोऽन्तस्त्वनयोस्तत्त्वदर्शिभिः उभयोरपि दृष्टोऽन्तस्त्वनयोस्तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि येन सर्वमिदं ततम् अविनाशी तु तद्विद्धि येन सर्वमिदं ततम् अविनाशी तु तद्विद्धि येन सर्वमिदं ततम् विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यस्योक्ताः शरीरिणः अन्तवन्त इमे देहा नित्यस्योक्ताः शरीरिणः अन्तवन्त इमे देहा नित्यस्योक्ताः शरीरिणः अनाशिनो अप्रमेयस्य तस्माद्युध्यस्व भारत अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत ययेनं वेति हन्तारं यश्चैनं मन्यते हतम् येनं वेति हन्तारं यश्चैनं मन्यते हतम्
येनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते उभौ तौ न विजानीतो नायं हन्ति न हन्यते उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन्नायं भूत्वा भविता वा न भूयः न जायते म्रियते वा कदाचिन्नायं भूत्वा भविता वा न भूयः न जायते म्रियते वा कदाचिन्नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि तस्मादपरिहार्यार्थे न त्वं शोचितुमर्हसि तस्मादपरिहार्यार्थे न त्वं शोचितुमर्हसि देहि नित्यमवध्योऽयं देहे सर्वस्य भारत देहि नित्यमवध्योऽयं देहे सर्वस्य भारत देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दन व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दन व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दन बहुशाखा ह्यनन्ताश्च बुद्धयो अव्यवसायिनां बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनां बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः वेदवादरता पार्थ नान्यदस्तीति वादिनः वेदवादरता पार्थ नान्यदस्तीति वादिनः वेदवादरता पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा जन्म कर्म फलप्रदाम् कामात्मनः स्वर्गपरा जन्म कर्म फलप्रदाम् कामात्मनः स्वर्गपरा जन्म कर्म फलप्रदाम् क्रिया विशेष बहुला भोगैश्वर्यगतिं प्रति क्रिया विशेष बहुलां भोगैश्वर्यगतिं प्रति क्रिया विशेष बहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्य प्रसक्तानां तयापहृत चेतसाम् भोगैश्वर्य प्रसक्तानां तयापहृत चेतसाम् भोगैश्वर्य प्रसक्तानां तयापहृत चेतसाम् व्यवसायात्मिका बुद्धिः समाधौ न विधीयते व्यवसायात्मिका बुद्धिः समाधौ न विधीयते व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्य विषया वेदा निस्त्रैगुण्यो भवार्जुन त्रैगुण्य विषया वेदा निस्त्रैगुण्यो भवार्जुन
त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेमात्मवान् निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेमात्मवान् हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे